जन्माद्यस्य यतोऽन्वयादितरतः सार्थे स्वभिज्ञः स्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यत् सूरयः तेजो वारिवृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्नः स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। भगवान् श्रीमन्नारायणः उपादान निमित्त कारणयोः माध्यमेन एतस्य जगतः सृष्टिपालन संहारं करोति। सः ईश्वरः संसारे स्थितानां विषयाणां ज्ञानवानः अस्ति। संसारे स्थितान् विषयान् प्रकाशितं करोति, परन्तु तस्य ईश्वरस्य विषये वयं ज्ञातुं न शक्नुमः। तस्य ईश्वरस्य कृते प्रकाशस्य आवश्यकता नास्ति। स स्वयमेव प्रकाशमानः अस्ति, स्वयं राजते ईश्वरात्। एतादृशः सः ईश्वरः संकल्पमात्रेण ब्रह्मणं सर्वं वेदम् अपाठयत्। यस्मिन् वेदे ब्रह्मर्षयः ऋषयः मोहिताः भवन्ति। तेजोवारिमृदां यतैः त्रिभिः तत्त्वैः पञ्चमहाभूतानाम् उपलक्षणं ज्ञायते। पञ्चमहाभूतैः निर्मितम् एतत् जगत्, अर्थात् पञ्चमहाभूतस्य पञ्चीकरण पद्धतिरूप सम्मिश्रणतः निर्मितम् एतत् जगत् सत्यमस्ति। यः भक्तः सो ध्यायति तस्य भक्तस्य हृदि स्थितम् अज्ञानरूपी अन्धकारं नाशयित्वा ज्ञानविवेकयोः उदयं कारयति। एतादृशं त्रिकालसत्यं नित्यसत्यस्वरूपम् ईश्वरं ध्यायाम इति वेदव्यासः मङ्गलचरणरूपेण वर्णयति, ईश्वरं स्तौति। पुनः वेदव्यासः वदति, धर्मः प्रोजितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमात्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वर सद्योरित्यवरुध्यते प्रकृतिभिः शुश्रूषुविस्ताक्षणात्। महामुनिना श्रीमन्नारायणेन ब्रह्मणे प्रदत्ते एतस्मिन् चतुश्लोकीरूपेण प्रदत्ते एतस्मिन् श्रीमद्भागवते अथवा महामुनिना श्रीवेदव्यासेन विरचिते एतस्मिन् श्रीमद्भागवते कपटः मत्सररहितस्य सज्जनानां कृते परमधर्मस्य वर्णनमस्ति। त्रितापनाशके एतस्मिन् श्रीमद्भागवते सज्जनानां कृते ईश्वरस्य यथार्थस्वरूपस्य वर्णनमस्ति। सज्जनानां कृते अनिवार्यरूपेण ज्ञातव्यस्य ईश्वरस्य यथार्थस्वरूपस्य वर्णनमस्ति। यदि पुण्यशालिनः जनः एतं श्रीमद्भागवतं शृणोति एव न, अपि तु श्रोतुम् इच्छति एव चेत् तस्य भक्तस्य हृदि सः ईश्वरः गत्वा स्थिरो भूत्वा निवासं करोति, निवसति, बद्ध भूत्वा वसति। तर्हि आत्मनः कल्याणार्थं भगवन्तं प्राप्त्यर्थम् अपरस्य साधनस्य किं प्रयोजनं भागवते सति इति वेदव्यासः वर्णयति। विचारयाम, यस्य भगवतः दर्शनं प्राप्त्यर्थं ब्रह्मर्षयः हिमालये गह्वरे कन्दरे उपविश्य घोरे वने उपविश्य फलाहारी वाताहारी भूत्वा जलाहारी भूत्वा घोरं तपश्चरन्ति, सः ईश्वरः श्रीमद्भागवतं श्रोतुम् इच्छति चेत् तस्य भक्तस्य हृदि आगत्य स्थिररूपेण निवासं करोति। तर्हि एतं भागवतं कीदृशमस्ति?
वेदव्यासः स्वयम् अस्माकं जिज्ञासायाः निवारणं कुर्वन् वदति भागवतं निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। वेदव्यासः वर्णयति हे भक्तिरसस्य ज्ञातरः हे भक्तिभावैः युक्ताः भक्ताः एतं भागवतं वेदरूपी कल्पवृक्षे फलितं पक्वं फलमस्ति। इतोपि शुकस्वामिनः मुखसम्बन्धेन आनन्दमयरसेन पूर्णमस्ति। एतस्मिन् भागवतरूपी फले त्यक्तव्याः विषयाः न सन्ति। रसयुक्तं फलम् अस्ति। भवन्तः पिबन्तु पानं कुर्वन्तु कदा पर्यन्तम् आलयं मोक्ष यदा पर्यन्तं मोक्ष न भवति तदा पर्यन्तं पृथिव्यां भवन्तः मुहुर्मुहुः वारं वारं पिबन्तु। एतेन फलेन कल्याणं भवति इति वर्णयति। इत्थं प्रकारेण वेदव्यासः मङ्गलाचरणरूपेण भागवतस्य कथा प्रारम्भे मङ्गलाचरणरूपेण श्लोकान् रचयति। इतः परं वयं कथायां प्रविशामः। यदा भगवान् श्रीकृष्णचन्द्र परमात्मा पृथिव्याः भारं हरणार्थं यदुवंशे अवतीर्य आगच्छति 25 शतवर्षपर्यन्तं पृथिव्याम् उपविश्य पूर्णरूपेण पृथिव्याः भारं हरणं कृत्वा सः भगवान् पुनः सुधाम गच्छति। यदा भगवान् सुधाम गच्छति भगवान् यदा पृथिवीं परित्यजति तस्य 7मे दिने अंके पृथिव्याम् अधर्मस्य साधकस्य कलेः प्रवेशः भवति। अधर्मस्य साधकः कली यदा पृथिवीं प्रविशति तत्पश्चात् शनैः शनैः पृथिवीतः धर्मस्य साधनानि लुप्तानि जातानि। अधर्मस्य विस्तारः जातः। सर्वत्र अशान्तपूर्ण वातावरणस्य सृजना जाता। भगवतः भक्ताः असहजताम् अनुभवन्तः अभवन्। ग्रामं नगरं त्यक्त्वा घोरं वनं प्रविशन्ति। तत्रापि अशान्तमयं वातावरणं दृष्ट्वा ते भगवतः भक्ताः भगवतः शरणं गच्छन्ति। भगवान् श्रीहरि भक्तवत्सलः भक्तान् प्रसादयति संबोधयति। तत्पश्चात् सुदर्शनम् आदिशति। सुदर्शनः यस्मिन् स्थाने गत्वा निवासं करोति तस्मिन् स्थाने सः कली प्रवेष्टुं न शक्नोति। भवन्तः तस्मिन्नेव स्थाने उपविश्य मम ध्यानं कुर्वन्तु इति भगवान् आदिशति। तत्पश्चात् सुदर्शनस्य पश्चात् ते भगवतः भक्ताः आगच्छन्ति। सुदर्शन पृथिव्यां विचरति। कस्मिन् स्थाने अहं वसामि स्वस्य कृते उपयुक्त स्थानस्य अन्वेषणं कुर्वन् भ्रमति। एकं स्थानं सः सुदर्शनः पश्यति यस्मिन् स्थाने अनेक वंशवृक्षाः आसन्। अनेके वृक्षाः आसन्। तत्र सुदर्शनः विराजमानः भवति। सुदर्शनस्य धारेण तत्र सुदर्शन यदा विराजमानः भवति तत्र धारेण तत्र किमभवत् गर्तः जातः अर्थात् सरोवरः निर्मितः। ततः जलं निःसृतं। तस्य जलस्य परितः सरोवरस्य परितः ते ऋषयः मुनयः उपविश्य भगवन्तं ध्यातुम् आरब्धवन्तः। चक्रस्य धारं संस्कृतभाषया निमिष कथ्यते। निमिषा निर्मितं नैमिषं नैमिषम् अरण्ये यस्मिन् नैमिषारण्यम्। वर्तमानसमये वयं नैमिषारण्यं क्षेत्रमिति शृणुमः। तस्मिन्नेव क्षेत्रे सः चक्रराजः सुदर्शनः आगत्य निवासं कृतवान् विराजमानः अभवत्। अतः भगवतः भक्ता प्रसन्नतया तस्मिन् स्थाने
भगवन्तं ध्यातुं समर्थाः अभवन्। तत्रैव गुह्य भगवन्तं ध्यात्वा ते भक्ताः आनन्दमग्नाः जाताः। कश्चित् कालानन्तरे तस्मिन्नेव स्थाने नैमिषे निमिषे क्षेत्रे ऋषयः शौनकादय सत्रं स्वर्गाय लोकाय सहस्रसममाशत। भगवतः विष्णोः अन्ये ऋषिमुनीनामपि प्रियं क्षेत्रमस्ति नैमिषारण्यं क्षेत्रं। तस्मिन् क्षेत्रे एकस्मिन् समये शौनकादयः ऋषयः स्वर्गादिलोकप्राप्त्यर्थं स्वर्गादिलोकस्य फलप्राप्त्यर्थम् अर्थात् सो गीयते इति स्वर्गः यस्मिन् लोके अपि यस्य गानं क्रियते अर्थात् वैकुण्ठलोकस्य फलस्य प्राप्त्यर्थं ते देवाः ते महर्षयः तस्मिन् क्षेत्रे नैमिषारण्ये क्षेत्रे सहस्रवर्षात्मकं ज्ञानयज्ञं कर्तुम् आरब्धवन्तः। सर्वत्र पृथिव्यां सर्वत्र प्रचारः प्रसारः जातः। नैमिषारण्ये पवित्रे क्षेत्रे शौनकादयः मुनयः दीर्घसत्रम् आरब्धवन्तः। वयमपि तत्र गच्छामः। तत्र भगवतः भक्ताः आगच्छन्ति। तेषां भक्तानां दर्शनं कर्तुं वयं प्राप्नुमः इति लालसया भगवतः भक्ताः तत्र आगतवन्तः। भगवतः लीला कथाः चरित्राणि वयं श्रोतुं प्राप्नुमः इति मत्वा सर्वे भगवतः भक्ताः तत्र आगच्छन्ति। तथैव प्रकारेण रोमहर्षणपुत्रः सुतः तीर्थाटनार्थं स भ्रममाणः आसीत्। प्रयागराजे यदा स प्राप्नोति तदा सः तत्र शृणोति नैमिषारण्ये पवित्रे क्षेत्रे शौनकादयः मुनयः दीर्घसत्रम् आरब्धवन्तः। तत्र भगवतः भक्ताः आगतवन्तः। तत्र गच्छामि चेत् सत्सङ्गः भवति, सज्जनानां दर्शनं प्राप्नोमि इति मत्वा सः सुतः नैमिषारण्यं क्षेत्रम् आगच्छति। शौनकादयः मुनयः तं सुतं दृष्ट्वा प्रसन्नाः भवन्ति, आतिथ्यसत्कारं कुर्वन्ति। भगवतः कृपया अद्य वयं भवन्तं द्रष्टुं समर्थाः सफलाः अभवम्। अस्माकं यज्ञः पूर्णः जातः। यज्ञस्य फलं वयम् इदानीमेव प्राप्तवन्तः। बहु प्रसन्नाः भवन्ति। परामर्शं कृत्वा ते तं सुतं व्यासपीठे स्थापयितुं प्रस्तावं स्थापयन्ति। सुतः विचारयति भगवतः भक्ताः सन्ति। भगवतः भक्ताः भगवतः कथाः श्रोतुम् इच्छन्ति। तर्हि भगवतः भक्तान् भगवतः कथाः श्रावयामि। बहु प्रसन्न भवति। अस्तु स्वीकरोति। सः तस्मिन् व्यासपीठे विराजमानः भवति। तैकदा तु मुनयः प्रातहुताग्नयः सकृतं सुतमासीनं पप्रचुरिदमादरात्। एकस्मिन् दिने स्वस्य नित्यनैमित्यादि हवनादि नित्यकर्माणि सम्पाद्य ते मुनयः तस्य सुतस्य पुरतः आगत्य करबद्धौ भूत्वा प्रश्नान् पृच्छन्ति। अर्थात् ते ऋषयः तस्य सर्वप्रथमं तस्य सुतस्य वर्णनं कुर्वन्ति, सुतं प्रसादयन्ति। हे भगवान्, त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युतः। भवान् तु सकलानि इतिहासपुराणानि धर्मशास्त्राणि अधीतवान्, सम्यक् रूपेण अधीतवान्। हे भगवान्, भवान् तु वेदव्यासस्य प्रियः शिष्यः अस्ति। वेदव्यास स्वस्य प्रियं शिष्यं मत्वा भवते शास्त्रे स्थितं निहितं गुह्यं ज्ञानं दत्तवान्। भवान् कोटिसूर्यसमान ज्ञानवान् अस्ति। एतस्मिन् समये भवान् अस्माकं
जिज्ञासायाः निवारणं कर्तुम् अर्हसि इति उक्त्वा ते ऋषयः तं सुतं प्रश्नान् पृच्छन्ति। ते ऋषयः वदन्ति किं श्रेयशास्त्रसारका स्वावतार प्रयोजनम् किं कर्म केवतारस्य धर्मः कं शरणं गतः। ते मुनयः पृच्छन्ति, हे भगवन्, किं श्रेय आत्मनः कल्याणार्थं भगवतः प्राप्त्यर्थं सर्वश्रेष्ठः मार्गः कः अस्ति? किं श्रेयः अस्ति? किं साधनं सर्वोत्कृष्टम् अस्ति? केन साधनेन तं ईश्वरं वयं प्राप्तुं शक्नुमः? प्रथमः प्रश्नः। द्वितीयः प्रश्नः पृच्छन्ति शास्त्रसारः कः? अनेकानि शास्त्राणि रचितानि सन्ति। तेषु शास्त्रेषु विविधाः मार्गाः वर्णिताः सन्ति। शास्त्रस्य सारतत्त्वं किम् अस्ति? निष्कर्षः किम् अस्ति? स्वावतार प्रयोजनं। तृतीयः प्रश्नः। भगवान् किमर्थम् अवतारं स्वीकरोति? अवतारस्य प्रयोजनं किम् अस्ति? चतुर्थः प्रश्नः। किं कर्म? भगवतः कर्म किम् अस्ति? किं कर्म करोति भगवान्? वयं तु संसारे विविधेषु कर्मेषु वयं संलग्नाः स्मः। सः भगवान् किं कर्म करोति? पञ्चमः प्रश्नः। केवतारस्य। भगवतः कति अवताराः सन्ति? षष्ठः प्रश्नः करोति धर्मः कं शरणं गतः? यदा भगवान् श्रीकृष्ण पृथिवीं त्यक्त्वा स्वधाम गतवान् तत्पश्चात् धर्म कस्य शरणे अगच्छत् इति ते ऋषयः तं सुतं स्वात् प्रश्नान् पृच्छन्ति। सुतः बहु प्रसन्नः भवति, स्वस्य गुरुं ध्यायति। तत्पश्चात् तेषां मुनीनां प्रश्नानाम् उत्तरं दातुम् आरभते।